श्री आपदुद्धारण हनूमत्स्तोत्रम्। अस्य श्री आपदुद्धारण हनूमत्स्तोत्रमहामन्त्रस्य विभीषण ऋषिः आपदुद्धारणो हनूमान् देवता आपदुद्धारण हनूमत्प्रसादसिद्ध्यर्थे जपे विनियोगः। वामे करे वैरिभीतम् वहन्तम् शैलम् परे शृङ्खलहारिटङ्कम् दधानमच्छच्छवियज्ञसूत्रम् भजे ज्वलत्कुण्डलमाञ्जनेयम्। सुपीतकौपीनमुदञ्चिताङ्गुलिम् समुज्ज्वलन्मौञ्ज्यजिनोपवीतिनम् सकुण्डलम् लम्बशिखासमावृतम् तमाञ्जनेयम् शरणम् प्रपद्ये। आपन्नाखिललोकार्तिहारिणे श्रीहनूमते अकस्मादागतोत्पातनाशनाय नमोऽस्तु ते। सीतावियुक्त श्रीरामशोकदुःखभयापः तापत्रितयसंहारिन्नाञ्जनेय नमोऽस्तु ते। आधिव्याधिमहामारिग्रहपीडापहारिणे प्राणापहर्त्रे दैत्यानाम् रामप्राणात्मने नमः। संसारसागरावर्तकर्तव्यभ्रान्तचेतसाम् शरणागतमर्त्यानाम् शरण्याय नमोऽस्तु ते। राजद्वारि बिलद्वारि प्रवेशे भूतसङ्कुले गजसिंहमहाव्याघ्रचोरभीषणकानने शरणाय शरण्याय वातात्मज नमोऽस्तु ते। नमः प्लवङ्गसैन्यानाम् प्राणभूतात्मने नमः। रामेष्टम् करुणापूर्णम् हनूमन्तम् भयापहम् शत्रुनाशकरम् भीमम् सर्वाभीष्टफलप्रदम्। प्रदोषे वा प्रभाते वा ये स्मरन्त्यञ्जनासुतम् अर्थसिद्धिम् यशः कीर्तिम् प्राप्नुवन्ति न संशयः। कारागृहे प्रयाणे च सङ्ग्रामे देशविप्लवे ये स्मरन्ति हनूमन्तम् तेषाम् नास्ति विपत्तदा। वज्रदेहाय कालाग्निरुद्रायामित तेजसे ब्रह्मास्त्रस्तम्भनायास्मै नमः श्रीरुद्रमूर्तये। जप्त्वा स्तोत्रमिदम् मन्त्रम् प्रतिवारम् पठेन्नरः राजस्थाने सभास्थाने प्राप्तवाते जपेद्ध्रुवम्। विभीषणकृतम् स्तोत्रम् यः पठेत् प्रयतो नरः सर्वापद्भ्यो विमुच्येत नात्र कार्या विचारणा। मर्कटेश महोत्साह सर्वशोकविनाशन शत्रून् संहर माम् रक्ष श्रियम् दासांश्च देहि मे।